11 मुखी हनुमान जी का यह मोस्ट पावरफुल मंत्र बजाते ही आपका सभी दुष्ट शत्रु अपनी ताकत खो देगा। भक्तों, सबसे पहले आप यह समझ लीजिए कि यह मंत्र बजाते ही आपके दुष्ट शत्रुओं की ताकत कैसे खत्म होगी, क्योंकि जैसे ही हनुमान जी के इस अमित शक्ति मंत्र की आवाज गूंजती है, यह आपके दुष्ट दुश्मन के शरीर और उसके दिमाग में चल रही आपके प्रति ईर्ष्या द्वेष की शक्ति को सोखना शुरू कर देता है और उसे ऐसा महसूस होने लगता है कि उसके अंदर से सभी प्रकार के क्रूर विचार जैसा सोचने समझने की शक्ति जा चुकी है और जो गंदा तंत्र या षड्यंत्र वह आपके खिलाफ कर रहा था वह अब खुद उसी पर भारी पड़ने लगा है। इस मंत्र के प्रभाव से बजरंगबली का भीम गदा उसके घमंड को चूर चूर कर देती है, जिससे वह चाहकर भी आपका बाल बांका नहीं कर पाता है और अपनी सारी दुष्ट ताकत खोकर पंगु की तरह लाचार हो जाता है। भक्तों, यदि आप भी ऐसे दुश्मनों से परेशान हैं जो अपनी ऊंची पहुंच या काली शक्तियों के दम पर आपको डरा रहा है और आपको नष्ट करना चाहता है, तो 11 मुखी हनुमान जी का यह शत्रु दर्प नाशक मंत्र आज से ही उनकी जरें हिला देगा। भक्तों, आप 11 मुखी हनुमान जी का स्मरण कर भूत प्रेत और सभी प्रकार के शत्रु बाधा से मुक्त करने की विनती करते हुए इस मंत्र उच्चारण पाठ को बजाकर संख्या के अनुसार पूरा 108 बार सुने और अपनी रक्षा का पूरा जिम्मा उन पर छोड़ दें। 11 मुखी हनुमान की यह वज्र शक्ति आपके दुश्मनों के षड्यंत्रों को अभी इसी क्षण से निष्फलीकुरु यानी बेकार करना और दसों दिशाओं में आपकी सुरक्षा करना शुरू कर देगी। भक्तों, सच्ची श्रद्धा भाव से पूरा श्रवण करें। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्प नाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्प नाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्प नाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्प नाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम। सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं। सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं। सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं। सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सह ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ॐ हुं सः ह्रीं अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलं च दुष्ट चेष्टां सदा वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयं घोर ईर्ष्या प्रभावं परमंत्र जालं च तत्क्षणं नाशय नाशय शत्रु बलं शत्रु तेजं शत्रु गर्भं च समूलं समय समय दश दिक्षु मम गृहं देहं कार्य क्षेत्रं च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटं प्रगति अवरोधक दोषं च सर्वतः निष्फली कुरु कुरु मम मार्गं निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। ओम हुम सह ह्रीम अमित शक्ति पुंजाय भीम गदाधराय शत्रु दर्पनाशकाय एकादश वदनाय सर्व बाधा प्रशमनाय मम विरोधिनः कायिक मानस बलम च दुष्ट चेष्टां सदः वारय वारय सर्वतमो गुण शक्तिं ध्वंसय ध्वंसय अदृश्य शत्रु भयम घोर ईर्ष्या प्रभावम परमंत्र जालम च तत्क्षणं नाशय नाशय शत्रु बलम शत्रु तेजम शत्रु गर्भम च समूलम समय समय दश दिक्षु मम गृहम देहम कार्य क्षेत्रम च अमोघ कवचेन रक्षतु रक्षतु अपरिज्ञात संकटम प्रगति अवरोधक दोषम च सर्वतः निष्फली कुरु कुरु मम मार्गम निर्विघ्नं कुरु वज्र शक्ति घेरेण मम सर्वतः पातु पातु स्वाहा। यदि आप चाहते हैं कि आपका कोई भी दुष्ट दुश्मन कभी आपके सामने सिर न उठा सके और आप एक निडर जीवन जिएं, तो आप सही कर्म करते रहें और संकट मोचन के इस शक्तिशाली मंत्र पाठ को 108 दिन तक नित्य एक बार पूरा श्रवण करें। वीडियो को लाइक, शेयर और चैनल को सब्सक्राइब कर इस दरबार की घंटी को जरूर बजाएं। 11 मुखी हनुमान जी पर भरोसा रखें, आपका जीवन शत्रु बाधा से शीघ्र मुक्त होगा।